देवीमाहात्म्यं प्रथमचरितं अध्यायं मधुकैरभवदम् ओं नमश्चण्डिकायी ओ मार्कण्डेय उवाच आर्कण्डेय उवाचीसूर्यमा निशामय निशामयतदुत्पत्तिं गदतो मम महामायानुभावेन यदा मन्वन्दराधिपा स बभूव महाभाग सावर्निस्तनयोरवे स्वारोचिषेन्दरे पूर्वं चैत्रवंशसमुद्भवा सुरदो नाम राजा ण्डले तस्य पालय प्रजापुत्राणि वौरसा बभूवु शत्रवो भूपा कोलाविद्वंसिनस्तदा तस्य तैरभवद्युत्ता मदिप्रबलदण्डिना न्यूनैरभि सतैर्युते कोलाविद्वंसिभिर्चिता तदः सुपुरमायादु निजदेशाधिपो भवन्त स महाभागस्तैस्तदा प्रबलारिभिः अमात्यैर्बलिभिर्दुष्टैर्दुर्बलस्य दुरात्मभि कोशो बलं चाबहृदम् तत्रापि स्वपुरे सदा ततो मृगया व्याजेन हृदस्वाम्य स भोपधी एकागी हयमारुह्य जगामागहनं वनं स तत्राश्रममद्राक्षी द्विजवर्य मुनिशिष्योवशोभिधं तस्तौकं चित्सकालं च मुनिनाथेन सत्कृता इदश्चेदश्च विचरं तस्मिन्मुनिवराश्रमे सोऽचिन्तयत्तदा तत्र मम त्वाकृष्टमानसा मत्पूर्वे पालितं पूर्वम् मया हीनं पुरं हि ही तत् मद्भृत्यैस्तै असद्वृत्तै धर्मदपाल्यते न वा न जाने स मे शूरहस्ति मदा मम वैरिवशं यादा कान् भोगानुपलप्स्यते ये मामनुगदा नित्यं प्रसाद धनभोजने अनुवृत्तिं ध्रुवं ते द्या कुर्वन्त्यन्यमहीभुजा असम्यक् व्ययशीलस्ते कुर्वद्भिः सददं व्ययं सञ्जिदस्सोदिदुःखेन क्षयं कोशो गमिष्यति एतच्चान्यच्च सददं चिन्तयामास पार्थिवा तत्र विप्राश्रमाभ्यासे वैश्यमेकं ददर्शसा स पृष्टस्तेन कस्त्वं भो हेदुश्चागमनेत्रका इव कस्मात् त्वं दुर्मना इव लक्ष्यसे इत्याकर्ण्यभजस्तस्य प्रणयोदितम् प्रत्युवाच सदं वैश्य प्रश्रो नृपं समाधिर्नाम वैश्योऽहम् उत्पन्नो धनिनाकुले पुत्रदारैर्निरस्तश्च धनलोपादसाधुभी विहीनश्च धनैर्दारी पुत्रैरादायमेश्च आप्तबन्धुभि सोऽहं पुत्राणां कुशलाम् अकुशलात्मिकां प्रवृत्तिं स्वजनानाञ्च धाराणां चत्रसंस्थिता किं नु तेषां गृहे क्षेमम् अक्षेमं किं नु साम्प्रतं कथं ते किं नु सद्वृत्ता दुर्वृत्ता किं नु मे सुधा राजोवाच यैर्निरस्तो भवान् लुप्तैः पुत्रदाराधिभीर्दनै तेषु किं भवदस्नेहम् अनुबध्नादिमानसं वैश्यौ वाजा एवमेतद्यदाप्राह भवानस्मद्गदं वजा किं करोमि न बध्नादि मम निष्ठुरदां मना यै सन्त्यज्यपितृस्नेहं धनलुब्धैर्निराकृता पथिस्वजनहार्दं च हार्दितेष्वेव मे मना किमेतद् न अभिजानामि जानन् अभिमहामदे यत्प्रेमप्रवणं चित्तं विगुणेष्व विबन्धुषु तेषां कृते मे निःश्वासो दौर्मनस्यं च जायते करोमि किं यत् न मनस्तेषु निष्ठुरम् मार्कण्डेय उवाजा तदस्तौ स विप्रा तं मुनिं समुपस्थितौ समाधिर्नामवैश्योऽसौ स च पार्थिवसत्तमा कृत्वा यदान्यायं यथार्हं तेन संविदम् उपविष्टौ कथा काश्चिचक्रदुर्वैश्यपार्थिवौ राजोवाजा भगवन्स्त्वम् अहं प्रष्टुम् इच्छाम्येकं वदस्व तद् दुःखाय यन्मे मनसा स्वचित्तायत्तदां विना मम त्वं हृदराज्यस्य राज्याङ्गेषु अखिलेष्वपि जानतोऽपि यदात्मस्य किमेदन्मुनिसत्तमा अयं च निघृतपुत्रे दारेभृत्यैस्तदो्छिता स्वजनेन च सन्ध्यक्तास्तेषु हार्दि तदाप्यति एवमेष तदाहं च द्वावप्यत्यन्तदुःखितौ दृष्टदोषेऽपि विषये मम त्वा तत् किमेतत् महाभाग यद् मोहज्ञानिनोरभि ममास्य च भवत्येषा विवेकान्दस्य मूढदा ऋषिरुवाजा ज्ञानमस्ति समस्तस्य जन्तोर्विषयगोचरे विषयाश्च महाभागा यान्दि चैवं पृथक् पृथक् दिवान्दाप्राणिना केजि द्रात्रावन्दास्तदापरे केचिद्दिवा तदा रात्रौ प्राणिनस्तुल्यदृष्टया ज्ञानिनो मनुजा सत्यं किं नोत्तेन हि केवलं यतो हि ज्ञानिनः सर्वे पशुपक्षिमृगादया ज्ञानं च तत् मनुष्याणां यत्तेषां मृगपक्षिणाम् मनुष्याणां च यत्तेषां तुल्यमन्यतथोभयो ज्ञानेऽपि सदि पश्येदान् पदङ्गाञ्चावजञ्जुषु कणमोक्षादृदान्मोहात् मानुषा मानुषामनुजव्याघ्रा साभिलाषासु प्रति लोभात् प्रत्युपकाराय नान्वेदान् किं न पश्यसि तदा विममधावर्ते मोहगर्ते निपातिता महामायाप्रभावेण संसारस्तिकारिणा तन्नात्रा विस्मयकार्यो योगनिद्राजगत्पदे महामाय हरेश्चै तत्ताय सम्मोह्य दे जगद् ज्ञानिनामभिचेदांसि देवी भगवतीः सा बलादागृष्य मोहाय महामाय प्रयच्छति तया विसृज्य देविश्वं त्रैलोक्यं सचराचरं सैषा प्रसन्नवरदा नृणां भवति मुक्तये सा विद्या परमा मुक्तेर्हेदुबोधासनातनी संसारबन्धहेतुश्च सैव सर्वेश्वरेश्वरी राजो वाजा भगवन् का हि सा देवी महामाये दीयाम्भवान् ब्रवीदि कदमुत्पन्ना सा कर्मास्यश्च किं द्विजा यत्प्रभाव च सा देवी यत्स्वरूपा यदुद्भवा यत तत्सर्वं श्रोतुमिच्छामि त्वत्तो वरा ऋषिरुवाजा नित्यैव स जगन्मूर्ति स्तया सर्वमिदं तदम् तदापि तत्समुत्पत्तिर्बहुधा श्रूयदा मम देवानां कार्यसिद्ध्यर्थम् आविर्भवति सा यदा उत्पन्नेति तदा लोके सा नित्याप्य अभिधीयते योगनिद्रां यदा अर्णवीकृते आस्तीर्य शेषमभजत् कल्पान्दे भगवान् प्रभु तदा द्वावसुरौ घोरौ विख्यातौ मधुकैडभौ विष्णुकर्णमलोद्भूतौ हन्तुं ब्रह्माणमुद्यधौ सनाभिकमले विष्णु स्थितो ब्रह्मा प्रजापति दृष्ट्वा तावसुरौ जोग्रौ प्रसुप्तं च जनार्दनम् तुष्टावयोगनिद्रान्तम् एकाग्रहृदयस्थिता विबोधनार्ताय हरेर्हरिनेत्रकृदालयम् विश्वेश्वरीं जगद्दात्रीं स्थितिसंहारकारिणीं निद्रां भगवतीं विष्णो रदुलां तेजसप्रभो ब्रह्मोवाजा त्वं स्वाहा त्वं स्वधा त्वं हि वषत्कारस्वरात्मिका सुधा त्वमक्षरे नित्ये त्रिधा मात्रात्मिकास्तिदा अर्धमात्रास्तिदा नित्या यानुच्चार्याविशेषदा त्वमेवासा त्वं सावित्री त्वं देवी जननी परा त्वयैतद्धार्यते विश्वं त्वय्यैतत्सृज्यदे जगत् त्वय्यैतत्पाल्यदे देवि दे त्वमत्स्यन्दे च सर्वदा विसृष्टौ सृष्टिरूपा त्वं स्थितिरूपा च पालने तदा संहृदिरूपान्दे जगतोऽस्य जगन्मये महाविद्या महामाया महामेधा महास्मृति महामोहा च भवदी महादेवी महासुरी प्रगर्दिस्त्वं हि सर्वस्य गुणत्रयविभाविनी कालरात्रिर्महारात्रिर्मोहरात्रिश्च दारुणा त्वं श्रीस्त्वमीश्वरी त्वं ह्री स्तुं बुद्धिर्बोधलक्षणा लज्जा पुष्टिस्तदा तुष्टिस्त्वं शान्ति क्षान्दिरेवजा गड्गिनी शूलिनी घोरा गदिनी चक्रिणी तदा शङ्गिनी चाभिनी बाणा भूषुण्डी परिखायुधा सौम्या सौम्यतराशेषा सौमेभ्यस्त्वदि सुन्दरी परापराणां परमां त्वमेव परमेश्वरी यच्च किञ्चित्क्विजिद्वस्तु सदा सद्वाखिलात्मिके कि तस्य सर्वस्य या शक्ति सा त्वं किं स्तूयसेमया यया त्वया जगत्स्रष्टा जगत्पादात्ति यो जगत् सोऽभि निद्रावशं नीदा कस्त्वां स्तोतुमिहेश्वरा विष्णुशरीरग्रहणा महमीशान एव जा कारिदास्तेयदोस्तस्त्वां कः स्तोदुं शक्तिमान् भवेत् सा त्वमित्तं प्रभावे, स्वैरुदारैर्देवि संस्तुता मोहयैतौ दुराधर्षा वसुरौ मधुकैडभौ प्रबोधं च जगत्स्वामी नियदामच्युदोलगो बोधं च क्रियतामस्या हुमेतौ महासुरौ हृषिरुवाजा एवं स्तुदा तदा देवी तामसी तत्र वेधसा विष्णो प्रबोधनार्ताय निहन्तुं मधुकैडभौ नेत्रास्य नासिका बाहु हृदयेभ्यस्तधोरसा निर्गम्यदर्शनेतस्तौ ब्रह्मणो व्यक्तजन्मना उत्तस्तौ च स्तया मुक्तो जनार्दना एकार्णवे हि शयना तत्तः च तौ मधुकैडभौ दुरात्मानावधि वीर्यपराक्रमौ क्रोधरक्तेक्षणौ हन्तुं ब्रह्माणां जनितोद्यमौ समुत्थाय तदस्ताभ्यां युयुदे भगवान् हरिः पञ्चवर्षसहस्राणि बाहुप्रहरणो विभो तावप्यदिबलोत्मत्तौ महामायाविमोहितौ उक्तवन्तौ वरोस्मत्तो वृहदामिति केशवम् श्रीभगवानुवाजा भवेदामद्य मे तुष्टौ मम वध्यावुभावभि किमन्येन वरेणात्र एतावद्धिवृतं मया ऋषिरुवाजा वञ्चिताभ्यामिदि तदा सर्वामाभोमयं जगद् विलोक्यताभ्यां गदितो भगवान् कमलेक्षणा आवां यत्रोर्वी सलिलेन परिप्लुदा ऋषिरुवाजा तदेत्युक्त्वा भगवदा शङ्खचक्रगदाभृता कृत्वा चक्रेण वैचिन्ने जगनेशिरसीतयो एवमेषा समुत्पन्ना ब्रह्मणा संस्तुता स्वयं प्रभावमस्या देव्यास्तु भूयः शृणु वदामि ते आय ॐ श्रीमार्कण्डेयपुराणे सावर्णिके मन्युन्दरे देवीमाहात्म्ये प्रथमः